आधारं सर्वविद्यानां हयग्रीवोपास्महे श्रीलक्ष्मीवल्लभारम्भां मध्यमान् अस्मदाचार्यलक्ष्मीन्दां वन्दे गुरुपरम्पराम् ॐ भवः ॐ स्वः ॐ मनः ॐ जनः ॐ तपः ॐ सत्यं सर्वदेवरेण भर्गो देवस्य धीमहि धियो जनः प्रचोदयात् ॐ आपो द्योतिसोमृतं ब्रह्मभूर्भुवस्वरं शुभाभ्यां शुभैकमनयोभ्ये मुहूर्ते श्रीमहाशिवरात्र्या प्रवर्तमानस्यात् ब्रह्मणः प्रतिप्राभ्ये श्वेतवराहनिर्वेदस्वरमन्त्रैकविके प्रथमवादे जम्बूद्वीपे भारतवर्षे प्रथमखण्डे मेरोदक्षिणविभागे श्रीवेङ्कटाचलस्य श्रीयः प्रगण्डाचलस्य पूर्वविभागे श्रीरङ्गास्य उत्तरदेशे कृष्णाकाव्यस्य मध्यदेशे भगवदालये भगवद्भागवताचार्यचरणसन्निधौ अस्मिन्वर्तमानेन व्यवहारेण चन्द्रमानेन प्रभवादिक्षतमन्त्राणां मध्ये श्रीविश्वावसुनामसंवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे अष्टम्यां वासरः वासरस्तु भृगुवासरयुक्तायां शुभनक्षत्रा शुभयोः शुभकरणैव ताजामस्यां शुद्धजवत्सरेवनेनस्या भगवतो नारायणस्या श्रीमद्विक्रान्तकोटिब्रह्मानारायणस्या श्रीयप्रणयपुरुषोत्तमस्या एतौ श्रीकृष्णप्रवासिनः श्रीभोलिनाथमेव श्रीश्रीनिवासस्वामिनः प्रीत्यर्थमस्या आत्रेयस्वत्रोद्भवस्या झान्सीराणीनाम्न्याः सह ब्रह्मस्या आत्रेयस्वत्रोद्भवस्या वेङ्कटसुशीलादेवीनाम्न्याः सह ब्रह्मस्या आत्रेयस्वत्रोद्भवस्या लक्ष्मीकुमारीनाम्न्याः सह ब्रह्मस्या आत्रेयस्वत्रोद्भवस्या वेंकटेश्वररावनामधेयस्या सह कुटुम्बस्या आत्रेयस्वत्रोद्भवस्या श्रीनिवासचरण्डाडीनामधेयस्या धर्मपत्नी श्रीलतानाम्न्याः सह कुटुम्बस्या आत्रेयस्वत्रोद्भवस्या जयहिंगरशर्मानामधेयस्या धर्मपत्नी कमलादेवीनाम्न्याः सह कुटुम्बस्या आत्रेयस्वत्रोद्भवस्या फणिकुमारशर्मानामधेयस्या धर्मपत्नी मधुशालिनीनाम्न्याः सह कुटुम्बस्या आत्रेयस्वत्रोद्भवस्या राजलक्ष्मीनाम्न्याः सह कुटुम्बस्या आत्रेयस्वत्रोद्भवस्या कुमारात्रेयनामधेयस्या धर्मपत्नी सुबहिमबिन्दूनाम्न्याः सह कुटुम्बस्या पराशरगोत्रोद्भवस्या कृष्णविशालनामधेयस्या धर्मपत्नी रम्यप्रणीतानाम्न्याः सह कुटुम्बस्या भारद्वाजगोत्रोद्भवस्या श्रीकरनामधेयस्या धर्मपत्नी मानसानाम्न्याः सह कुटुम्बस्या भारद्वाजगोत्रोद्भवस्या श्रीरामनामधेयस्या धर्मपत्नी अनुराधानाम्न्याः सह कुटुम्बस्या काश्यपसगोत्रोद्भवस्या मायालक्ष्मीनाम्न्याः सह कुटुम्बस्या काश्यपसगोत्रोद्भवस्या शिवप्रसादनामधेयस्या धर्मपत्नी श्रीवल्लीनाम्न्याः सह कुटुम्बस्या युवालगोत्रोद्भवस्या वेङ्कटरमेशनामधेयस्या धर्मपत्नी श्रीदेवीनाम्न्याः सह कुटुम्बस्या वसिष्ठगोत्रोद्भवस्या शरच्चन्द्रनामधेयस्या धर्मपत्नी निहितानाम्न्याः सह कुटुम्बस्या वल्लट्टगोत्रोद्भवस्या चन्द्रशेखरनामधेयस्या धर्मपत्नी सुब्रह्मण्येश्वरीनाम्न्याः सह कुटुम्बस्या कुलकुलगोत्रोद्भवस्या भट्टाभिनामधेयस्या धर्मपत्नी पद्मानाम्न्याः सह कुटुम्बस्या विष्णुगोत्रोद्भवस्या अरुणप्रकाशनामधेयस्या धर्मपत्नी स्मितानाम्न्याः सह कुटुम्बस्या पुष्पालगोत्रोद्भवस्या आदिशिववरप्रसादनामधेयस्या धर्मपत्नी सत्यवाणीनाम्न्याः सह कुटुम्बस्या नवनन्दलगोत्रोद्भवस्या अञ्जनाप्रियानाम्न्याः सह कुटुम्बस्या विष्णुगोत्रोद्भवस्या ललितम्मानाम्न्याः सह कुटुम्बस्या सुब्रह्मण्यगोत्रोद्भवस्या मालकुण्डयनामधेयस्या धर्मपत्नी अञ्जम्मानाम्न्याः सह कुटुम्बस्या पवनिबल्लगोत्रोद्भवस्या निरञ्जनकुमारनामधेयस्या धर्मपत्नी वेङ्कटदुर्गानाम्न्याः सह कुटुम्बस्य सबान्धवस्य सपरिवारस्य क्षेमस्थैर्यधैर्यविजयाभयाैरारोग्य ऐश्वर्याभिवृद्ध्यर्थं मेतरो श्रीक्षेत्रवासिनः श्रीभुनिलासमेर श्री श्रीनिवासस्वामिनः नित्यबालारण्ये गोक्षेत्रे पूजां करिष्ये।